वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला कृते हार्दिकं स्वागतं व्याहरामि। अहं डॉक्टर एस.टी.के.एस्. रंगाचार्युलु आंध्रदेशीयः राजमहेन्द्रनगरे संस्कृतकलाशालायाः प्राचार्यपदवीं निरूह्य इदानीं निवृत्तः। अद्य तावत् कौण्डभट्टकर्तृक भूषणसारग्रन्थे मुख्यांशाः केचन पाठयामि। अत्र तावत् व्यापारस्य आख्यातार्थत्वे नाम प्रत्ययार्थत्वे ये दोषाः वर्तन्ते तेषां विवरणम्। एवं व्यापारस्य आख्यातार्थत्वे गच्छद्यकर्मणि द्वितीया चतुर्थ्यो चेष्टायामनध्वनि इति पाणिनिसूत्रविरोधः, तथा व्यापारस्य धात्वर्थत्वे एव प्रमाणभूततया भूवादिसूत्रस्य विवरणम्। एवं भावनाप्रतीतिः सकर्मकधातुषु यथा वर्तते तथा अकर्मकधातुष्वपि भावनाप्रतीतिरस्त्येव इत्यस्य प्रतिपादनम् अत्र पाठयामि। आदौ व्यापारस्य आख्यातार्थत्व अंगीकारे ऋचवचनविरोधः तथा दोषबाहुल्यञ्च दृश्यते। फलव्यापारौ धात्वर्थौ इति वैयाकरणसिद्धान्तः, नाम मुनित्रियसिद्धान्तः। न कस्यापि आख्यातार्थत्वमिति मुनित्रियवचनम्। दार्शनिक सिद्धान्तेषु न केवलं युक्तिप्राधान्यं अपितु उक्तिप्राधान्यम्। उक्तिप्राधान्यं नाम ऋषिवचन प्राधान्यं। वेदान्तशास्त्रे एव अत्रापि न केवलं युक्तिप्राधान्यम् उक्तिप्राधान्यमपि आवश्यकं। द्वयोर्मध्ये उक्तिप्राधान्यस्यैव प्रधानम् आवश्यकञ्च। प्रकृतिप्रत्ययार्थनिर्णयः केवलं व्याकरणस्मृत्यधीनः। ऋषिसम्मतिः व्यापारस्य धात्वर्थे एव वर्तते। फलमात्रं धात्वर्थः, व्यापारस्तु आख्यातार्थः इत्युक्तौ तु सत्तार्थकभूधातोः लटि घटो भवति इति प्रयोगः लोकशास्त्रप्रसिद्धः। सत्तारोपधात्वर्थफलाश्रयत्वेन घट इत्यस्य कर्मसंज्ञायां कर्मणि द्वितीया प्राप्नोति, तथा घटो भवति इत्यस्य स्थाने घटं भवति इति अनिष्टप्रयोगः स्यात्। तथैव धात्वर्थसत्तानुकूलव्यापाराश्रयत्वेन घटस्य कर्मसंज्ञा च प्राप्नोति। व्यापाराश्रयत्वेन कर्तृसंज्ञा, फलाश्रयत्वेन कर्मसंज्ञा च उभयं प्राप्नोति। उभयोरपि प्राप्तिरस्ति। उभयोः प्राप्तयोः कुत इति चेत् अयम् अकर्मकः धातुः भूधातुः। अकर्मकधातुषु फलस्य व्यापारस्य च एकाधिकरणवृत्तित्वं वर्तते। यः व्यापाराश्रयः स एव फलाश्रयः। एवञ्च फलाश्रयत्वेन कर्मसंज्ञा प्राप्नोति, व्यापाराश्रयत्वेन च कर्तृसंज्ञा च प्राप्नोति। उभयोः प्राप्तयोः आकडारादेकासंज्ञा यापरानवकाशा च इति सूत्रकारनियमात् कर्तृसंज्ञया कर्मसंज्ञायाः बाधः। यदि न स्यात् तु आख्याता व्यापारस्य आख्यातार्थत्वे तादृश बाधः वक्तुं नैव शक्यते इति। तथा द्वितीयापत्तिः दुर्वारा।
वैयाकरणमते तावत् आकडारादेकासंज्ञायदिसूत्रप्रवृत्त्या परया कर्थसंज्ञया कर्मसंज्ञाया बाधा तु द्वितीयापत्तिर्नास्ति। तथा व्यापाराश्रयत्वेन घटस्य कर्तृत्वात् तदभिहितत्वेन अभिहिते प्रथमा इति घटो भवति इति प्रथमैव भवति इष्टरूपं सिद्ध्यति, नाम साधुप्रयोगः सिद्ध्यति। यदा तु निजर्थव्यापारविवक्षायां भूधातोः ण्यन्ताद् लटि भावयति घटं देवदत्तः इति प्रयोगः लोके दृश्यते। स च प्रयोगः शास्त्रसम्मतः। अकर्मकधातूनां निच्प्रत्यये अकर्मकाः सकर्मकाः भवन्ति निजर्थव्यापारस्य सत्त्वात्। एवं स्थिते व्यापारस्य आख्यातार्थत्वाङ्गीकारे भावयति घटं देवदत्तः इति निजन्तप्रयोगे सत्तारूपधातुर्धपराश्रयत्वेन कर्मसंज्ञायां कर्मणि द्वितीया तथैव घटो भवति इति अन्यन्तेपि धातुर्धपराश्रयत्वेन घटस्य कर्मसंज्ञायां कर्मणि द्वितीयापि स्यात्, द्वितीयैव स्यात्। यतः व्यापारस्य आख्यार्थार्थत्वात्। धातुर्धव्यापाराश्रयत्वं कर्तृत्वम् इत्युक्तरीत्या कर्तृत्वाभावात् कर्तृसंज्ञायाः प्राप्तिर्नास्ति, तया बाधकल्पनमपि न घटते। न हि परया कर्तृसंज्ञया बाधा तु न द्वितीयापत्तिरिति वक्तुं शक्यते खलु। यतः व्यापारस्य आख्यातार्थत्वे धात्वर्थत्वं नास्ति। एवञ्च धात्वर्थत्वाभावात् तथा वक्तुं नैव शक्यते, द्वितीयापत्तिर्दुर्वारा। किञ्च व्यापारस्य आख्यातार्थत्वस्वीकारे पाचयति ओदनं देवदत्तः विष्णुमित्रेण इत्यादि निजन्तप्रयोगे कर्तृतृतीया न सिद्ध्येत्। यतो हि विष्णुमित्रः ओदनं पचति इति अन्यन्तप्रयोगे स्वतन्त्रकर्ता इति सूत्रमनुसृत्य यः स्वतन्त्रः नाम स्वेच्छाधीनप्रवृत्तिनिवर्तकः स एव कर्ता इत्यर्थः तत्सूत्रात् लभ्यते। स्वातन्त्र्यञ्च क्रियानिर्वर्तने स्वेच्छाधीनप्रवृत्तिनिवर्तकत्वमेव। नाम पाकक्रियायां प्रवृत्तिः कर्तृधीनैव, निवृत्तिरपि तदधीनैव। यद्यपि काष्ठादिषु तत्तद्व्यापारः वर्तते, ज्वलनादिरूपव्यापारः, परन्तु जलनादिरूपे व्यापारे काष्ठादीनां प्रवृत्तिः निवृत्तिश्च न काष्ठाद्यधीना किन्तु कर्तृधीनैव। अतः स्वव्यापारे कारकान्तरव्यापारे च कर्तुरेव सर्वात्मना स्वातन्त्र्यम्। एवञ्च पाकक्रियात्मकव्यापाराश्रयत्वेन विष्णुमित्रस्य कर्तृत्वम्। यथा विष्णुमित्रः अन्येन पुरुषेण नाम देवदत्तेन पाकक्रियायां प्रेरणा वर्तते, प्रेर्यते, तदा तत्प्रयोजको हेतुश्च इति सूत्रेण कर्तुः प्रयोजकस्य हेतुसंज्ञा कर्तृसंज्ञा च भगवता विहिता। संज्ञाद्वयं तत्र वर्तते, हेतुसंज्ञा विहिता, कर्तृसंज्ञा च विहिता, तयोः विरोधः नास्ति। तेन देवदत्तस्य कर्तृसंज्ञा सिद्ध्यति। स एव प्रयोजककर्ता। विष्णुमित्रस्य तु प्रयोज्यकर्तृत्वं। यतः प्रयोजककर्ता प्रेरितः विष्णुमित्रः, तत्र प्रेरकः प्रयोजककर्ता। एवञ्च प्रेरकस्य प्रयोजककर्तृत्वं, प्रेर्यमानस्य विष्णुमित्रस्य प्रयोज्यकर्तृत्वं तेन सूत्रेण हेतुश्चादिसूत्रेण तत्प्रयोजको हेतुश्चादिसूत्रेण भवति। प्रयोज्यकर्तुः विष्णुमित्रस्य कर्तृकरणयोस्तृतीया इति सूत्रेण कर्तृतृतीया भवति। प्रयोजककर्तुः प्रधानव्यापाराश्रयत्वेन प्रबुद्धधातुर्धव्यापाराश्रयत्वेन तत्र प्रथमा भवति,
प्रयोज्यकर्तुः विष्णुमित्रस्य तु कर्तृतृतीय एव भवति। तदा पाचेति ओदनं देवदत्तः विष्णुमित्रेण इति साधुप्रयोगः। एवं व्यवस्थायां व्यापारस्य तिङर्थत्वे नाम आख्यातार्थत्वे धात्वर्थव्यापार अनाश्रयत्वेन विष्णुमित्रस्य स्वतन्त्रकर्ता इति सूत्रविहितकर्तृसंज्ञाया अभावात् कर्तृकरणयोस्तृतीया इति सूत्रविहितकर्तृतृतीयायाः अप्रवृत्त्या शास्त्रसम्मतः शिष्टप्रयोगः न सिद्ध्येत्। न हि करणे तृतीया कर्तुं शक्यते। साधकतमं करणम् इति सूत्रबोधितकरणत्वस्य अत्र अभावात् विष्णुमित्रस्य अकर्तृत्वे देवदत्तस्य हेतुसंज्ञाभावात् हेतुमतिचायसूत्रेण धातोः प्रेरणार्थकिनिचः अप्रवृत्त्यापत्तिश्च। अयं महान् दोषः। सूत्रद्वयोस्य प्रवृत्तिर्नास्ति। कर्तृकरणयोस्तृतीया इति सूत्रस्य प्रवृत्तिर्न स्यात्। एवं हेतुमतिचायसूत्रविहितहेतुसंज्ञा च न प्राप्नोति इति तत्सूत्रविरोधश्च प्रसज्यते। एवञ्च हेतुमतिचायसूत्रेण धातोः प्रेरणार्थकनिचः अप्रवृत्त्यापत्तिः। व्यापारः धात्वर्थः इति वैयाकरणमतरीत्या तु निचः प्रकृत्यर्थव्यापाराश्रयत्वेन तस्य प्रधानत्वात् देवदत्तस्य कर्तृत्वं सिद्ध्यत्येव। ऋषिवचनविरोधः न प्रसज्यते। अपि च गत्यर्थकर्मणि द्वितीया चतुर्थ्यो चेष्टायामनध्वनि इति सूत्रं वर्तते खलु। तेन सूत्रेण कर्मण्येव द्वितीया विभक्तिः एवं चतुर्थी विभक्तिश्च विहिता। वस्तुतः चतुर्थी विभक्तिः सम्प्रदानसंज्ञायां चतुर्थी विभक्तिः विप्रायगां ददाति। अत्र तावत् कर्मार्थे द्वितीया विभक्तिः कर्मार्थे एव चतुर्थी विभक्तिश्च गत्यधिकर्मणि इति सूत्रेण विहिता। वस्तुतः कर्तृविभक्तिं कर्म इति सूत्रेण कर्मसंज्ञायां कर्मणि द्वितीया इति द्वितीया विभक्तिर्विहिता सूत्रकारेण। एवं कर्मणायाम् उपदेशे सम्प्रदानम् इति सूत्रेण सम्प्रदानसंज्ञायां चतुर्थी सम्प्रदाने इति सूत्रेण चतुर्थी विभक्तिः विहितैव। यथा विप्रायगां ददाति इत्यादौ। गच्छधिकर्मणि इति सूत्रेण तु ग्रामं ग्रामाय वा गच्छति इत्यादौ कर्मण्यर्थे द्वितीया चतुर्थ्यो विहितौ। गच्छधिकर्मणि इत्यस्य गत्याद्यर्धकधातुप्रयोगे नाम गमृधात्वर्थव्यापारजन्य फलाश्रये कर्मणि द्वितीया चतुर्थ्यौ स्तः इति उभयविभक्तिविधानम् अस्मिन् सूत्रेण वर्तते। विप्रायगां ददाति रजकाय वस्त्रं ददाति इत्यादौ गत्यर्थकधातुसमव्यवहाराभावात् सम्प्रदानचतुर्थ्यैव न तु कर्मणि द्वितीया। विप्रायगां ददाति धातोः स्वस्वत्वनिवृत्तिपूर्वकपरस्वत्वापादनम् अर्थः। एवं रजकाय वस्त्रं ददाति इत्यादावपि तत्र गत्यर्थकधातुसमव्यवहारः नास्ति। अतः कर्मणि द्वितीयायाः प्रवृत्तिरेव नास्ति। तत्र सम्प्रदानचतुर्थ्यैव। एवं स्थिते विष्णुमित्रः ग्रामं गच्छति इत्यण्यन्तप्रयोगे गमनानुकूलव्यापाराश्रयत्वेन विष्णुमित्रस्य कर्तृत्वं तादृशव्यापारजन्य उत्तरदेशसंयागानुकूलव्यापाराश्रयत्वेन ग्रामस्य कर्मसंज्ञा च सिद्ध्यति। तथैव प्रसिद्धिर्वर्तते। यदा देवदत्तः विष्णुमित्रं ग्रामं गच्छतु इति प्रेरयति नाम प्रेरकः देवदत्तः प्रेर्यः विष्णुमित्रः तदा देवदत्तस्य प्रेरकस्य पुरुषस्य देवदत्तस्य तत्प्रयोजको हेतुश्चायि सूत्रेण हेतुसंज्ञायां तथैव कर्तृसंज्ञायां च विधानात्
देवदत्तस्य प्रयोजककर्तृत्वं सिद्ध्यति। प्रयोज्यकर्तुः विष्णुमित्रस्य तु कर्तृसंज्ञायां सत्यां गतिबुद्धिप्रत्यवसानार्थशब्दकर्माकर्मकाणामणिकर्तासनौ इति सूत्रेण अन्यन्ते यः कर्ता तस्य विष्णुमित्रस्य ण्यन्ते कर्मसंज्ञाविधानात् द्वितीया विभक्तिः प्रवर्तते। अन्यन्ते कर्मणः ग्रामस्य हेतुमन्यन्ते नाम हेतुमन्निचि कृते गच्छद्धकर्मणि द्वितीया चतुर्थ्यो चेष्टायामनध्वनि इति सूत्रेण द्वितीयायाः चतुर्थ्याश्च भगवता सूत्रकारेण उक्तत्वात् ग्राममिति द्वितीयान्तप्रयोगः। ग्रामाया इति चतुर्थ्यन्तप्रयोगश्च शास्त्रतः साधुर्भवति। एतत्सर्वं व्यापारस्य धातुर्धत्ते एव सिद्ध्यति, आख्यातार्थत्वे न विसिद्ध्यति। सूत्रे गच्छद्धकर्मणि इत्यस्य गम्मुलुधात्वर्थव्यापारजन्यफलाश्रये कर्मणि इत्यर्थात् व्यापारस्य धात्वर्थ यदि शाब्दिकमते एव शिष्टप्रयोगसिद्धिः स्पष्ट एव। आख्यातार्थत्वे तु नाम व्यापारस्य आख्यातार्थत्ववादिनां मते तु शिष्टप्रयोगस्य असिद्ध्या द्वितीया चतुर्द्विविधानपर ऋषिवचनविरोधः दुर्वार एव खलु। किञ्च पचुधातोः ण्वुलुतृचौ इति सूत्रेण कर्तृर्थे तृच्प्रत्यये पक्ता इति भवति। देवदत्तपक्ता इत्यत्र पाककर्तृ अभिन्नः देवदत्त इति शाब्दबोधः प्रसिद्धः। मीमांसकमतरीत्या लिङ्गोर्तव्यप्रत्ययान्तेष्वेव भावनायाः वाच्यत्वात् कृदन्तेषु तादृश आख्यातस्य अभावेन देवदत्तस्य पाककर्तृत्वमपि न सिद्ध्येत्। अपि च समानकर्तृयोः पूर्वकाले इति सूत्रविरोधश्च प्रसज्यते तस्मिन् मते। यतो हि समानकर्तृयोः क्रिययोः पूर्वकालवृत्तिक्रियायां वर्तमानात् धातोः क्त्वाप्रत्ययः भवति इति तत्सूत्रार्थः। व्यापारस्य धात्ववाच्यत्वे नाम धात्वर्थत्वाभावे सूत्रविरोधः सुस्पष्ट एव। अत्र व्यापारस्य धात्वर्थत्वे मुनिवचनमेव प्रमाणं। भूवादयो धातवः इति सूत्रं, तच्च द्विपदं सूत्रं। प्रथमान्तसामानाधिकरण्यनिर्देशेन नाम भूवादयः धातवः इति सामानाधिकरण्यनिर्देशेन ये भूवादयः ते धातवः इत्युच्यन्ते, धातुसंज्ञकाः भवन्ति इति अर्थः सूत्राद् अवगम्यते। सूत्रे भूवादयः इत्यत्र भूश्च वाश्च भूवौ इति द्वन्द्वसमासः। आदिश्च आदिश्च आदि इत्येकशेषः। तत्र एकशेषे प्रथमः आदिशब्दः प्रभृतिवाचकः, द्वितीयस्तु प्रकारवचनः। प्रकारः नाम सादृश्यम् इत्यर्थः, नाम प्रकारवचनः सादृश्यवाचकः इत्यर्थः। देवदत्ताख्याः अभिरूपतराः पक्षवन्तः इत्युक्ते देवदत्तप्रकार इत्यर्थप्रतीतिवत् वासदृशाः इत्यर्थः आयाति। भूवौ आदि येषां ते भूवादयः इति पुनः बहुव्रीहिः। तथा च भू आदि नाम भूप्रभृतयः, वा आदि नाम वासदृशाः धातवः इति सूत्रार्थः फलति। सूत्रकारेण पठितः यः गणपाठः भू येधा स्पर्धा इत्येवं
తత్రస్థాః భూప్రభృతయో వా సదృశాः धातवः इत्युच्यन्ते वा सादृश्यं च क्रियावाचकत्वेन तथा च क्रियावाचनोभ्वादयः धातुसंज्ञाः स्मृति सूत्रार्थः अनेन धातूनामेव न हि भ्वादिगणपठितत्वमेव धातुत्वम् इति वक्तुं शक्यते यतो हि अव्ययेषु विकल्पार्थकः वा शब्दः अस्ति तथा धातुपाठे वा गतिकन्धनयोर् इत्यपि पठितः गणपठितस्य धातोः अव्ययसंयोजकस्य च वा इति वर्णसादृश्यं वर्तते गणपठितत्वात् यथा तिबादयः तथा अव्ययसंयोजकाद्विकल्पार्थकाद् वा इत्यस्माच्च तिबादयः भवेयुः तद्दोषवारणा एव आदिशब्दः सूत्रकारेण पठितः सादृश्यवाची आदिशब्दः तत्र शब्दद्वयं वर्तते एकशेषे आदिश्च आदिश्च आदि इति एकः आदिशब्दः प्रभृतिवाचकः अन्यः आदिशब्दः सादृश्यवाचकः प्रकारवाची अतः विना क्रियावाचकत्वं गणपतित्वमात्रेण धातुत्वं वक्तुं नैव शक्यते विकल्पार्थक वा शब्दादीनामपि धातुत्वे तस्मादपि त्रिबादयः स्युः इति महान् दोषः प्रसज्यते वार्धस्य विकल्पस्य वा भविष्यति वा अभवतु इत्येवं भूतभविष्यत्कारसम्बन्धाभावेन क्रियात्वाभावात् न विकल्पार्थकस्य वा इत्यव्ययस्य धातुत्वापत्तिः न हि गतिगन्धनयोरर्थनिर्देशः नियामकः यतो हि भगवता सूत्रकारेण पाणिनिमहर्षिणा भेदस्पर्धा इत्येवं संहितया पठितः संहितापाठे भूसत्तायां एदवर्थौ स्पर्धसङ्घर्षे इत्येवं रीत्या नास्ति धातूनां सत्तार्थकत्वं न निर्दिष्टं भगवता सूत्रकारेण भूसत्तायां एदवर्थौ वा गतिकन्धनयोः इत्येवम् अर्थनिर्देशस्तु अनन्तरकारिका भीमसेनादिमहर्षयः निदिर्दिशुरिति महाभाष्यकारैः पतञ्जलिमहर्षिभिरेव समर्थसूत्रे भाष्ये अर्धानादेशात् इति विस्पष्टतया उक्तं धातूनाम् अनेकार्थं तु प्रयोगतो अनुसर्तव्यम् उपसर्ग समव्याहारात् धात्वर्थः बहुधा वर्तते उपसर्गेण धात्वर्थः परादन्यत्र नीयते प्रहाराहार संहार विहार प्रहार विहार विहारवतु अनि इत्यादिना भर्तृहरिणा उक्तमेव एवञ्च धातूनाम् अनेकार्थत्वं प्रयोगतः अवगम्यते तदेव अनुसर्तव्यम् एवञ्च व्यापारस्य आख्यातार्थत्वे धातुवाच्यत्व अभावात् क्रियावाचकत्वं नास्ति इति कृत्वा भू येध स्पर्धा इत्यादीनां धातुत्वमेव न स्यात् व्यापारस्य धात्वर्थत्वम् इत्येव ऋषिसम्मतम् आख्यातार्थस्तु न ऋषिसम्मतं ऋषिवचनविरोधः दुर्वार एव तर्हि सकर्मकधातुषु तु क्रियाप्रतीतिः वर्तते न तत्र सन्देहः परन्तु भू असा इत्यादि अकर्मकधातुषु क्रियाप्रतीतिरस्ति वा न वा इत्येवं सन्देहः वर्तते खलु तत्रापि नाम अकर्मकधातुष्वपि क्रियाप्रतीतिः अस्त्येव भूवादयो धातवः समानकर्तृकयोः पूर्वकाले गच्छद्धिकर्मणि द्वितीया चतुर्थ्यो चेष्टायामनध्वनि इत्यादि सूत्रैः सर्वेषां धातूनां क्रियाप्रतीतिरस्तीति भगवतैव सूचितम् अयमेव सिद्धान्तः खलु भगवता पतञ्जलिना स्पष्टीकृतं च एतत् सर्वं परन्तु घटोऽस्ति घटो भवति घटः विद्यते
इत्यादि अकर्मकधातुप्रयोगेषु धातृर्थफलमात्रस्य प्रतीतिरिति शङ्का। यतो हि तत्तत्कारसम्बन्धरूपसत्ताया एव प्रतीतिः न तु क्रियायामिति तेषाम् आशयः। अत एव किं करोति इति प्रश्ने पश्यति इत्यादिवत् अस्ति इति नोत्तरं। परन्तु शाब्दिकमते सकर्मकेषु फलव्यापारयोरुभयोरपि धात्वर्थत्वेपि अकर्मकधातूनां फलमात्रवाचिनां धातुत्व अनापत्तिः इति व्यापारस्य आख्यातार्थत्ववादिनां शङ्का। एवं स्थिते भट्टोजिदीक्षितैरुक्तम् अस्त्यादावपि धर्म्यंशे भाव्ये भावना अस्त्येव। यदा धात्वर्थपरस्य भाव्यत्वेन नाम साध्यत्वेन विवक्षा तदा क्रियायाः प्रतीतिः सुस्पष्टैव। स्पष्टतया कुतो न प्रतिभाति? तादृशप्रतीत्यभावे किं कारणम् इति चेत् फलव्यापारयोः सामानाधिकरण्यं नाम एकाधिकरणवृत्तित्वमेव कारणम्। सर्वोपि यः कश्चित् पदार्थः भाव्यत्वेन विवक्षितः स क्रियारूपो भवति। यथा पुत्रमिच्छति पुत्रीयति, कविरिव आचरति कवयति, शब्दं करोति शब्दायते, न इव आचरति नति इत्यादौ भावनाप्रतीतिः एव खलु। अत्र च कारणं शब्दशक्तिप्रभावः, शब्दशक्तिस्वभावः। अतः साध्यत्वेन विवक्षायाम् अकर्मकधातुष्वपि फलभागस्य सत्तादेः भाव्यत्वेन विवक्षितत्वात् क्रियाप्रतीतिः अक्षतैव। स गतो ततो न वा इति प्रश्ने एकं पुरुषं प्रति अन्यः एवं पृच्छति, सः वृद्धः आत्मीयः अस्मदीयः गतो न वा इति। तादृशप्रश्ने महता प्रयत्नेन अस्ति इति समाधानं वक्तुं। तादृशप्रयोगः लोके प्रसिद्धः एव। प्रश्नकरणेन भाव्यस्य जिज्ञासा गम्यते। सा च जिज्ञासा भाव्यस्य बोधनेनैव निवर्तते इति भावना प्रतीयते एव। अस्त्यादीनाम् उत्पत्त्यर्थकत्वे भावना अतिस्पष्टतया प्रतीयते एव। घटोऽस्ति इत्यादौ अस्पष्टतया प्रतीतिः अस्तु तथा, परन्तु उत्पत्त्यर्थकभूधातोः प्रयोगे भावना अतिस्पष्टतया प्रतीयते। यथा वाल्मीकिरामायणे बालकाण्डे सीताविवाहसमये तत्र राजवंशवर्णने रोहितो लोहितादासीत् दुन्धुः तस्य सुतो अभवतु। अस्मिन् श्लोके आसीत् अभवतु इत्येतौ अकर्मकधातु उत्पत्त्यर्थकावेव, नाम क्रियाप्रतीतिरस्ति एव तत्र, न केवल फलप्रतीतिरेव किन्तु क्रियाप्रतीतिरपि स्पष्टतया भासते। अतः भावना प्रतीयते एव तत्रापि। किं करोति इति प्रश्ने पचति, पश्यति, गच्छति, स्वपिति, करोति इत्युत्तरवत् अस्ति इत्युत्तरमपि सम्भवत्येव खलु। अकर्मकधातुविषयेऽपि क्रियाप्रतीतिरस्ति इति वैयाकरणोक्तरीत्या सकर्मकधातुप्रयोगे पचति, पश्यति, गच्छति इत्यादि प्रयोगे यथा प्रतीतिर्वर्तते, क्रियाविषयकप्रतीतिर्वर्तते, भावनाप्रतीतिर्वर्तते, भावना स्पष्टं प्रतीयते, तद्वदेव अत्रापि अस्ति इत्युत्तरमपि सम्भवत्येव। यथा आसन्नविनाशं कञ्चित् उद्दिश्य किं करोति इति प्रश्ने पचति इत्युत्तरं प्रसिद्धं, परन्तु
अस्ति इत्युत्तरस्य लोकप्रसिद्धिर्वर्तते। किं करोति इति प्रश्ने पचति इत्युत्तरं यथा प्रसिद्धम् अस्ति इत्युत्तरमपि प्रसिद्धमेव लोके आसन्नविनाशमुद्दिश्य। एवञ्च आसन्नविनाशित्वेन प्राणधारणरूपव्यापारस्य सत्त्वात्। यदि प्राणधारणं नास्ति प्राणव्यगमः तथा प्रश्नस्यैव उत्तिर्नास्ति किं करोति इति प्रश्नस्य। तत्र आसन्नविनाशे कर्मेन्द्रियव्यापारस्य अभावेपि ज्ञानेन्द्रियव्यापारस्य अक्षतत्वात् प्राणधारणम् अस्त्येव। तदा किं करोति इति प्रश्ने अस्ति इत्युत्तरं प्रसिद्धमेव खलु। अत एव मुरतः इत्युत्तरम् अस्ति इति न प्रसिद्धम्। यत्र तु स्पष्टतया निश्चिते किं करोति इति प्रश्नः पाकादिविशेष अवगमनाय भवति। अकर्मकधातुविषये नाम अकर्मकधातुष्वपि भावनायाः सत्त्वादेव कर्तरिकर्मव्यतिहारे इति सूत्रेण व्यत्यनुषते व्यतिस्ते इत्यादौ आत्मनेपदविधानं संगच्छते। सूत्रे कर्मव्यतिहारे इत्यस्य क्रियाविनिमये इत्यर्थः। अकर्मकेषु क्रियाव्यतिहाराभावात् धातुर्धस्य व्यापारस्य धातुर्धत्वाभावेन सूत्रकरणसंगतिः न घटते। असंगति स्पष्टैव। किंच अकर्मकेषु भावनाविरहे लडादिव्यवस्थैव न संगच्छते। वर्तमाने लटु इति सूत्रेण लड् विधीयते। तत्र धातोः इच्छधिक्रियते। तृतीयाध्यायपर्यन्तम् अयमधिकारः। वर्तमाने इति धातोरित्यस्य विशेषणं। तथा च वर्तमानकारकक्रियावृत्तेर्धातोः लड् भवति इति सूत्रार्थः। लक्कर्मणि च भावे च अकर्मकेभ्यः इति अकर्मकेभ्यः धातुभ्यः भावे कर्तरि लडादयः विहिताः। एवञ्च अकर्मकाणां धातूनां क्रियावाचित्वाभावे अकर्मकेभ्यः धातुभ्यः लडादिविधानं कथं वा संगच्छते। तस्मात् सकर्मकाणां धातूनां फलव्यापारवाचित्वं यथा शास्त्रसम्मतं यथा लोकप्रसिद्धं तथैव अकर्मकाणामपि फलव्यापारवाचित्वं शास्त्रानुशिष्टमेव लोकप्रसिद्धमेव। एतावता अस्मिन् पाठे व्यापारस्य आख्यातार्थत्वे ऋषिवचनविरोधः तदशिष्यसंज्ञाप्रमाणत्वात् इत्यादि ऋषिवचनविरोधः दोषबाहुल्यं च प्रसज्यते। गच्छद्धकर्मणि द्वितीया चतुर्थ्यो चेष्टायामनध्वनि इति सूत्रेण कर्मार्थे द्वितीया चतुर्थ्यौ विहितौ तद्विधानञ्च न संगच्छते। व्यापारस्य धातुर्धत्ते ऋषिवचनमेव सर्वथा प्रमाणं भूवादयो धातवः इति सूत्रं। यथा सकर्मकधातुषु फलव्यापारयोः उभयोः प्रतीतिः अकर्मकधातुष्वपि उभयोरपि प्रतीतिः। फलस्य यथा प्रतीतिः क्रियायापि प्रतीतिः। उभयप्रतीतेः सत्त्वात् व्यापारः धात्वर्थ एव न तु आख्यातार्थः इति मुनित्रय सिद्धान्तः इत्येवं विषयाः अत्र विचारिताः।